ॐ पयः पृथिव्यां पय ओखदीकु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्दुमयं हरिः ॐ दधिक्राव्नो अकारिकं जिष्णोरस्वस्य वाजिनः सुरभीनो मुखाकरप्रण आयुगुंखीतारिकथ हरिः ॐ घृतं मिमिक्षे घृतमस्य यो निर्घृते श्रितो घृतं वस्य धाम अनुखवधमावह मादयस्व स्वाहा कृतं वृखाभवक्षीयवयं हरिः ॐ पञ्चनद्यः सरस्वतीमपीयन्ति ससरोतसः सरस्वती तु पञ्चधा सोदेशे भवत्सरितः हरिः ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनः श्वेतः श्वेताक्षोरुणसे रुद्राय पशुपतये कर्णाद्यम् अवलिप्ता रौद्रा नभोरूपाः पाजन्याः हरिः ॐ युवा सुवासः परिवीत आगत् स ऊश्रेयान् भवति जायमानः तं धीरासः कवय उन्नयन्ति साध्यो मनसा देवयन्तः हरिः ॐ सुजातो ज्योतिखा सहसर्म परुथमा सदत्स्वः वासो अग्ने विश्वरूपगुं संव्ययस्वविभावसो हरिः ॐ यज्ञोपवीतं परमं पवित्रं प्रजापते यत्सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतमसि यज्ञस्त्वा यज्ञोपवीतेनोपनयामि हरिः ॐ त्वां गन्धर्वा अखनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान् यमादमुच्यत हरिः ॐ अक्षन्नमिव दन्त्यः प्रिय अदूखत अस्तोखत स्वः नवो विप्रानविष्टया मतियोजान्विन्द्रते हरिः ॐ ओखधीः प्रतिमोदतं पुष्पवतीः प्रसूहरीः अश्व इव सजहरिर्विरुधः पारैष्णवः काण्डात् काण्डात् परोहन्ति परुखः परुखस्परि एवानो दुर्वे प्रतनुसहस्रेण शतेन च हरिः ॐ सिन्दूरिव प्राध्वने सुघनाशो वातप्रमियः पतयन्ति जवाः घृतस्य धारा अरुखो नवाजि काष्ठाभिन्दन्नोर्मिभिः पिबमानः हरिः ॐ अहिरीव भोगैः परजेति बाहुं जायाहेतिं परिबाधमानः हस्तगनो विश्वावयुनानि विद्वान् पुमान् पुमाघुं सम्परिपातुं विश्वतः हरिः ॐ धूरसि धूर्वधूर्वन्तं धूर्वतं जोष्मान् धूर्वतीतं धूर्वयं वयं धूर्वामः देवानामसि वनितमगुं ससनितमं पपरितमं जुष्टतमं देवहूतमं हरिः ॐ नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौः समवर्तता पदव्यां भूमिर्दिशः स्तोत्रान् तथा लोकान् अकल्पयन् हरिः ॐ जाहा फलिनिर्जा अफला अबुकपाजाश्च पुप्पिनी बृहस्पति प्रसूताश्च नो मुञ्चन्त्वगुंनसः हरिः ॐ जत्पुरुषेण हविषा देवाजयमतन्वत वसन्तोऽस्यासीदाज्यं द्विग्म इद्मः शरद्धवीः हरिः ॐ हिरण्यगर्भः
समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुतिम् कस्मै देवाय